वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुः गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। अभीष्टसिद्ध्यर्थं पूजितो यः सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओङ्कारं ममलेश्वरम् परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं घुष्मेशं च शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दम् वाराणसी नाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिशो जये। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ जपाकुसुम शङ्काशं काश्यपेयं महाद्युतिं तमो तमो रिङ्पा सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जप ॐ दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यवाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्या विमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्ररौद्ररौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलशभाभासं रविपुत्रयमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं नमामि तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलशभाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुमसङ्काशं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्खतुषाराभां क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुमसङ्काशं। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं ददे शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुम्। सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेङ्कुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं बलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं कुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराव क्षीरोदानवसम्भवं नमामि शशिनं स्वमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कं समप्रभं कुमारं सख्यहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं कां च सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिङ्कुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्कासं काश्यपेयं महादित्यं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गोकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दं मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाव्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं रूपं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमों सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रेवाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्य देवानां च ऋषीणां च गुरुं कान्तं सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं कश्यपेयं महादितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभां क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ छाया जपाकुसुम सङ्काशं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। हृदकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्काशं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महादितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्काशं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रह मस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं जपाकुसुम सङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं। क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्काशं कश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं प्रियङ्गों कलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमासां मासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्ध कायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं। तं केतुं प्रणमाम्यहं जपाकुसुमसङ्काशं काश्यपेयं महादेवं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभां क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमावासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभां क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभां क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकम्। रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम शङ्का जपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं स्वं शम्भोर्मुकुटभूषणं। धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसभावासं रविपुत्रं यवाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। मुकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसभावासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसभावासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसभावासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धारिणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यं प्रियं गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्य देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरमर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाश पुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्काशं काश्यपेयं महादितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकुलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरमर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्काशं काश्यपेयं महादितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियं गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं कुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरं अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महादितिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्काशं काश्यपेयं महादितिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकुलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं। रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ ब्रह्मा मुरारिस्त्रिपुरं त्रिकारे भानुः शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनि राहुकेतवः सर्वे ग्रहा क्षेमकरा भवन्तु। ॐ ॐ ब्रह्मा मुरारिस्त्रिपुरं त्रिकारे भानुः शशि भूमिसुतो बुधश्च। ब्रह्मा मुरारिस्त्रिपुरं त्रिकारे भानुः शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनि राहुकेतवः सर्वे ग्रहा क्षेमकरा भवन्तु। ॐ ॐ ब्रह्मा मुरारिस्त्रिपुरं त्रिकारे भानुः शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनि राहुकेतवः सर्वे ग्रहा क्षेमकरा भवन्तु। ॐ शिव परात् परं शिव ओङ्कारात् शिव तव शरणं नमामि शङ्कर भवानी शङ्कर उमा महेश्वर तव शरणम्। ॐ शिव परात् परं शिव ओङ्कारा शिव तव शरणं नमामि शङ्कर भवानी शङ्कर उमा महेश्वर तव शरणम्। ॐ शिव परात् परं शिव ओङ्कारा शिव तव शरणं नमामि शङ्कर भवानी शङ्कर उमा महेश्वर तव शरणम्। ॐ शिव परात् परं शिव ओङ्कारा शिव तव शरणं नमामि शङ्कर भवानी शङ्कर उमा महेश्वर तव शरणम्। ॐ ब्रह्मा मुरारिस्त्रिपुरं त्रिकारे भानुः शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनि राहुकेतवः सर्वे ग्रहा क्षेमकरा भवन्तु। ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदर्णसम्भवं नमामि शशिनं स्वभं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि। बृहस्पतिं कुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि। अर्धकायं महावीर्यं चन्द्रादित्य विमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदर्णसमं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यं प्रियं गोकुलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पति। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरमर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकां गर्भसम्भूतं तं राहुं प्रणमाम्यं पलाशपुष्पसङ्काशं तारकाग्रहं मस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिसङ्गतसाराव क्षीरोदार्णवसमं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यं प्रियं गोकुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरमर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिसङ्गतसारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरमर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिसङ्गतसारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिसङ्गतसारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणदायकं प्रणमाम्यहम् प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरमर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिसङ्गतसारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च। गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुनिमनालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमावासं रविपुत्रं हेमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं हरकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदर्णवसम्भवं नमामि शशिनं स्वमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमामि ह्रीं प्रियं लोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दिमनालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमावासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं हर्दकायं महावीर्यं चन्द्रादित्यमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महादितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं स्वमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं सत्यहस्तं तं मङ्गलं प्रणमामि प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दिमनालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् जपाकुसुम सङ्कासं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दिमृणालाभं दैत्यानां च परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमावासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमसं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं स्वमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं। भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्वरमार्दकायं। महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ जपाकुसुमसङ्काशं काश्यपेयं महादीपं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। ददे शङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमामि। प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभम् बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरं अर्धकायं। महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुमसङ्काशं कश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। ददे सङ्गतसाराम्भं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं नमामि बृहस्पतिं। कुन्दिमलालावं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरमर्दकायं। महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुमसङ्काशं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि सजनं सोमं शम्भोर्मुकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकं तं नमामि बृहस्पतिं। कुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरमर्दकायं। महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्काशं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि सजनं सोमं शम्भोर्मुकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमामि। प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरर्धकायं। महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहं मस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुमसङ्काशं काश्यपेयं महादितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे सङ्गतसारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं सत्यहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गो कलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि हिमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसभाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुत्रसङ्काशं तारकाग्रहमस्तकम् रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं महाद्युतिं काशिपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारशक्तिहस्तं च मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं कुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरमर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं रामं प्रणमाम्यहं पालासपुष्पसङ्काशं तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्कतसारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमावासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरमर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुत्रसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदानवसम्भवं नमामि शशिनं स्ववं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गोकुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमामि देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जल समावासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुत्रसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं तं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदानवसम्भवं नमामि शशिनं शोभं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरूणां काञ्चनं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रोक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरमर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुत्रसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं। तं केतुं प्रणमाम्यहं। जपाकुसुम शङ्कासं काश्यपेयं मादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्कटसारावं क्षीरोदानवसमं नमामि सजिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्देवं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। कुन्दिमलालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रोक्तारं भार्गवं प्रणमामि। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि। शनैश्चरम् अर्धकायं महावीरं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तां राहुं प्रणमाम्यहं। पालासपुष्पसङ्कासं तारकाग्रहमस्तकं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं गतिपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदानवसमं नमामि सशिरं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमामि। प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि। शनैश्चरमर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं नासं कश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदानवसम्भवं नमामि। सचनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमतं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काचिपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदानवसम्भवं नमामि। सजनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमारविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि। शनैश्चरमर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पालासपुष्पसङ्कासं तारकाग्रहमस्तकं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदानवसम्भवं नमामि। ससनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं। प्रियं गोकुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि। शनैश्चरमर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रुद्रं रुद्रात्मकं घोरं। तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काश्यपेयं मादितं तमोरिं सर्वपापग्नं प्रणतोऽस्मि दिवाकरं हृदय सङ्गतसारावं क्षीरोदारणं सम्भवं नमामि सुशिनं त्वमं शम्भोर्मुकुटभूषणं धरणीं गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं मङ्गलं प्रणमामि। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकसंतं नमामि बृहस्पतिं हेमं कुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रोक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महामिरिं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पालात्पुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणम्यं। जपाकुसुम सङ्कासं महाजपाकुसुम सङ्कासं काश्यपेयं महाजितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदार्णव सम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीं गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यतरोपेतं तं बुधं प्रणमामि गुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं देभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हें कुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं कशिपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदार्णवसमं नमामि शशिनं स्वभं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमामि। प्रियङ्गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमामि। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिङ्गुमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीं गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमामि। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकार्यं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं। तं केतुं प्रणमाम्यहं। जपाकृतं सङ्कातं काश्यपेयं मारुतिं तमोरे सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधेशङ्गतुषारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यं। प्रियङ्गोकलिकाश्याम रूपेण प्रथमं गुदं सौम्यं सौम्यगुणोपेतं तं गुदं प्रणमाम्यं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोके सन्तं नमामि बृहस्पतिं। हिङ्कुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरं। हर्दकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमदं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकृतं सङ्कासं काश्यपेयं मादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। निसङ्गतसारावं क्षीरोदानवसम्भवं नमामि शशिनं स्वं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं सत्यहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिं कुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमामि। नीलाञ्जलसमावासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरं। हर्दकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमर्चकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गोकलिकाश्यामं रूपेण प्रतिमं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। कुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमामि। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिसङ्गतसारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमामि। प्रियङ्गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिङ्कन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरं। हर्दकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ जपाकुसुम सङ्कासं महाकाश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिसङ्गतुषारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरं। हर्दकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्कासं काश्यपेयं मादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाक् नदीसङ्गतसारावं क्षीरोदानवसम्भवं नमामि सजनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमामि। प्रियङ्गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमामि। देवानां च सेनां च गुरुं शङ्कररूपिणं देवानां च ऋषीणां च गुरुं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पति। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनिमर्धकायं। महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि सङ्गतसारावं क्षीरोदानवसमं नमामि सचनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पति। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्य। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि वर्धकायं। महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्य। पलाशपुष्पसङ्कासं तारकाग्रहमधरं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि सङ्गतसारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि हर्दकायं। महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। जपाकुसुम दधि सङ्कतसारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्य। प्रियङ्गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि। शङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि दधिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं कुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यं नीलाञ्जलसमावासं रविपुत्रं भीमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शरणमर्धकायं महावीर्यं चन्द्रादित्यमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। रौद्रं रुद्रात्मकं पलाशपुष्पसङ्काशं तारकाग्रह मस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काशीपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि विरतं कृतं बृहस्पतिं हेमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरमर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। दैत्यानां च ऋषीन् देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि तं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं त्रिलोकेशं तं नमामि बृहस्पतिं कुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमामि नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरभरतकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्काशं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमामि नीलाञ्जलसमावासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरवर्धकायं महावीर्यं चन्द्रादित्यमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि सजनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं। रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि हर्दकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यं जपाकुसुम सङ्कासं काश्यपेयं माधवं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदारणसम्भवं नमामि शशिनं सोमं शम्भोरं कुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यं प्रियं गोकलिका श्यामं रूपेण प्रथमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमामि देवानां च ऋषीणां च गुरुं कां च सन्निवं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं प्राञ्जलसमावासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैर्मर्दिकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसभावासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं तं च सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमामि नीलाञ्जलसमावासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैर्मर्दकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमावासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं। तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावां क्षीरोदानवसम्भवं नमामि शशिनं स्वमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकुलिकाश्यामं रूपेण प्रथमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं रामं प्रणमाम्यहं पलाश पुष्पसङ्कासं तारकाग्रहमस्तं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम शङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसाराभं क्षीरोदानवसम्भवं ददानि सजनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रं कुमारं सत्यहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकुलिकाश्यामं रूपेण प्रथमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं गुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिङ्कुलिमलालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्य विमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रह मस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्व पापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकुलिकाश्यामं रूपेण प्रथमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम शङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावां क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकुलिकाश्यामं रूपेण प्रथमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रथमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमामि देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं सर्वं दैत्यानां परमं गुरुं सर्वसात् प्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजम् छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुत्रसङ्काशं तारकाग्रमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम शङ्काशङ्काशपेयं महादुतं तमोरिं सर्वपापविनं प्रणतोऽणवसम्भवं नमामि शशिनं स्वभं शम्भोरं गुरुभूषणं धरणिं गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्य प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यं देवानां च च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं मुकुन्दमृणालाभम् दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैः अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ जपाकुसुम सङ्काशं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावां क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सहस्रशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसभाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैः अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिसङ्कतसाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं कुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्काशं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्कतसारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं प्रियं गोकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमामि देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमामि नीलाञ्जलसभाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैः अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणम्यं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकम् रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपां जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं। तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषारावं क्षीरोदर्णसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियं गोकुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रोक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसभावासं रविपुत्रं यमाग्रजं छायामार्तनसम्भूतं तं नमामि शनैश्वरमर्धकार्यं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्काशं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् दधीं शङ्खतुषारावं क्षीरोदर्णसम्भवं नमामि सजनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकार्यं महावीर्यं चन्द्रादित्यमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् दधि शङ्खतुषारावं क्षीरोदर्णसम्भवं नमामि सजनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसभावासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैर्कार्यं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषारावं क्षीरोदर्णवसम्भवं नमामि शशनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकार्यं महावीर्यं चन्द्रादित्यवर्धनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि शङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमामि प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसभावासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरं अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काश्यपेयं मादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। तदेशं क्षीरोदानवसमं नमामि ससनं सोमं शम्भोरं कुटुम्बभूषणं धरणीगर्भसम्भूतं विद्युत्कं समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं मादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। शशिचन्द्रतारं क्षीरोदार्णवसम्भवं नमामि शशनं सोमं शम्भोरं कुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोरं कुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। कुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकम् गौरुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। शङ्खे दधि शङ्खसदाराभं क्षीरोदार्णवसम्भवं नमामि शशनं सोमं शम्भोरं कुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणताम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोको सन्तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यं नीलाञ्जनसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यं पलाशपुत्रसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमामि नीलाञ्जलसभाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जवाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्कतसाराभं क्षीरोदार्णवसम्भवं नमामि शचनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं सौम्यं सौम्य गुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसभाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसाराभं क्षीरोदार्णवसम्भवं नमामि शशनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमामि नीलाञ्जलसभाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसभाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकार्यं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं। प्रणमाम्यहं। जपाकुसुम सङ्कासं काचिपेयं महादतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधि सङ्गतुसारावं क्षीरोदानवसम्भवं नमामि सजनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं सत्यहक्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुण्डमनालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसभा भासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं जपाकुसुम सङ्कासं काचिपेयं महादितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि सङ्कतुसाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं। प्रियं गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोक्यसं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमामि। जपाकुसुम सङ्कासं काश्यपेयं महादित्यं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि सङ्गतसारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं भूषणं धरणी गर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमामि। प्रियङ्गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। कुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि सङ्गतसारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि सङ्गतसाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यं मृदनं सिंहकागर्भ सम्भूतं तं राहुं प्रणमाम्यहं। पलाशं पुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्कासं जपाकुसुम सङ्कासं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ददे शङ्खतुषाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रोक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैः। अर्धकार्यं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशं पुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि सङ्गीतसाराभं क्षीरोदार्णवसम्भवं नमामि सजनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्य सौम्यगुणोपेतं तं बुधं प्रणमामि। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। कुन्दिमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमामि। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमामि। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि सङ्गतुषारावं क्षीरोदानवसम्भवं नमामि सजनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकलिका सौम्यं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमामि। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसभां समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ जपाकुसुम सङ्कासं काश्यपेयं ॐ जपाकुसुम सङ्कासं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि सङ्गतुषाराभं क्षीरोदानवसम्भवं नमामि शशनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियं गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्प। पुष्पसङ्काशं तारकागणमर्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम सङ्काशं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि सङ्गतसाराभं क्षीरोदानसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियं गोकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दविष्णुं मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमामि। नीलाञ्जलसमाभासं रविपुत्रं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्निं प्रणतोऽस्मि दिवाकरं। दधि सङ्गतुसाराभं क्षीरोदार्णवसम्भवं नमामि शशनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसभाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारका ग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्ख तुषारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमामि। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसभाभासं रविपुत्रहिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्करसुसाराभ्यं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमामि। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जलसमाभासं रविपुत्रेवाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकार्यं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम सङ्काशं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोके सङ्तं नमामि बृहस्पतिं हिमकुन्द मृणालाभं दैत्यानं परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं निमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महाप्रियं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमामि पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम संकासं काचिपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकर। दधि संगतसारावं क्षीरोदानवसम्भवं नमामि सजनं सोमं शम्भोरं कुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यं प्रियङ्गो कलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमामि देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं कुन्दमिलालाभं दैत्यानां परमं गुरुं सर्वसात प्रवक्तारं भार्गवं प्रणमामि नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकार्यं महावीर्यं चन्द्रादित्यमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम संकासं काचिपेयं महादितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि संगतसाराभां क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोरं कुरुभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रिपुपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकार्यं महावीर्यं चन्द्रादित्यमर्दनं सिंहकाकायगर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्प संकासं तारकाग्रहं मस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम संकासं काश्यपेयं महादितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि संगतसारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमामि नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम संकासं काश्यपेयं महादितिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधि संगतसारावां क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकायं महावीर्यं चन्द्रादित्यमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं। जपाकुसुम संकासं काचिपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकर। दधि संगतसारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोरं कुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसभावासं रविपुत्रमेवाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैः। अर्धकार्यं महावीर्यं चन्द्रादित्यवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिङ्कुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जलसमाभासं रविपुत्रं हिमाग्रजं छायामर्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महादितं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतुषाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैः। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं जपाकुसुम सङ्कासं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदानवसम्भवं नमामि सजनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिङ्कुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकार्यं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यं सौम्य गुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं हिमाग्रजं छायामार्तण्डसम्भूतं तं नमामि। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतुसाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभां दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसभावासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकार्यं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ जपाकुसुम शङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसारावं क्षीरोद्धारणं सम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पति हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमामि पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ जपाकुसुम शङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्गतसाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमामि प्रियङ्गुकलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसभाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम शङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधि सङ्कतुसारावं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जलसभाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकार्यं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमामि पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। जपाकुसुम शङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदानवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जलसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। अर्धकार्यं महावीर्यं चन्द्रादित्यविमर्दनं सिंहकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं, तं केतुं प्रणमाम्यहम्। ॐ ब्रह्मा मुरारिस्त्रिपुरान्तकारी मानो शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ॐ ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहा क्षेमकरा भवन्तु, सर्वे ग्रहा क्षेमकरा भवन्तु। ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहा क्षेमकरा भवन्तु। ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओङ्कारं ममलेश्वरम् परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यं च विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं घुष्मेशं च शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति, सप्तजन्मकृतं पापं स्मरणेन विनश्यति। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये, श्रीविश्वनाथं शरणं प्रपद्ये। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः, ॐ शान्तिः, ॐ शान्तिः। ॐ नमो नमः।